मम प्राणानादायास्तङ्गाः असौ व्यापूर्यते स सर्वेषां भूतानां प्राणैरापूर्यते ममे प्रजायाम पशूनां मम प्राणैरापूरिष्ठाः असौ व्यपक्षेयते स सर्वेषां भूतानां प्राणैरपक्षेयते ममे प्रजायाम पशूनां मम प्राणैरपक्षेष्ठाः अमोनि नक्षत्राणि सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति च सर्पन्ति च ममे प्रजायाम पशूनां मम प्राणैरपप्रसृपतमोसृपत इमे मासाश्चार्धमासाश्च सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च ममे प्रजायाम पशूनां मम प्राणैरपप्रसृपतमोसृपत इम ऋतवः सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च ममे प्रजायाम पशूनां मम प्राणैरपप्रसृपतमोसृपत अयगुं संवत्सरः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च ममे प्रजायाम पशूनां मम प्राणैरपप्रसृपमोसृप यगुं इदमः सर्वेषां भूतानां प्राणैरपप्रसृप इदमः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च ममे प्रजायाम पशूनां मम प्राणैरपप्रसृपमोसृप यगुं रात्रिः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च ममे प्रजायाम पशूनां मम प्राणैरपप्रसृपमोसृप ॐ भूर्भुवः स्वः एतद्वमिथुनं मानमिथुनगुं प्रीठिवम्